जगद्गुरु श्री भारती तीर्थ महास्वामिभिः श्री शारदा स्वर्णरथ समर्पणा पद्यावलिः। ॐ श्रीशङ्कर गुरुतं ससमर्चित पदाम्बुजे शारदे रथमारोह सौवर्णं सर्वमङ्गले स्वर्गादिसुखसन्धात्री स्वर्णसच्छाय विग्रहे स्वर्णस्यन्दनमारुह्य सर्वान् पालय शारदे। भक्तिप्रिये भद्रदात्री भक्तानामभयप्रदे भक्त्या समर्पयाम्येनं जम्बूनदमयं रथम्। हिरण्यगर्भवामाङ्गी हरिदस्वादिसेविते हिरण्यरथमारोह हिताय जगतां सदा। कनकाभरणैर्युक्ते कविता विभवप्रभे कार्तस्वरमयं मातः आरोह रथमुत्तमम्।